सर्वेभ्यः प्रणामाः। सप्ताहद्वयात् अस्माभिः शास्त्रप्रवेशो न कृतः। तत्र मम व्यस्ततायाः कारणेन समयः न प्राप्तः, क्षम्यताम्। अद्य वयं कांश्चित् विषयान् चर्चयामः। वैशेषिकदर्शनं कुत्र अस्ति? हाँ, एवम्। अत्र केचन विशेषाः अस्माभिः अवलोकनन्यायेन द्रष्टव्याः। अहं किञ्चित् पूर्वं गच्छामि। वायुप्रकरणे वस्तुतस्तु वायुप्रकरणे अस्माभिः केचन विषयाः पुनरवलोकनीयाः इति मया चिन्तितम्। तत्र पश्यन्तु, वायुः तावन् न प्रत्यक्षः। प्रत्यक्षस्पर्शाश्रयत्वात् वायुः द्रव्यम्, वायुवाख्यं द्रव्यं किञ्चित् साधितम्। अर्थात् वायुगत स्पर्शः अस्माकं प्रत्यक्षसिद्धः, अस्माकम् अनुभवसिद्धः। एवञ्च वायुगतः विलक्षणस्पर्शः किञ्चित् द्रव्याश्रितः स्पर्शगुणत्वात् इति वायुगतेन विलक्षणस्पर्शेन वायुरूपं द्रव्यं किञ्चित् सिद्ध्यति इति शास्त्रकारेण प्रतिपादितम्। तत्र सामान्यतो दृष्टा च विशेषः इति वायोः अनुमेयत्वं तत्र प्रसादितम्। वायुः अनुमीयते। एवञ्च कथम् अनुमीयते इत्युक्ते सामान्यतो दृष्टेन अनुमानेन अनुमीयते। सामान्यतो दृष्टञ्च तद्भवति यत्र व्याप्तिः प्रत्यक्षसिद्धा न भवति। एवञ्च साक्षात् प्रत्यक्षसिद्धया व्याप्त्या, यथा उदाहरणं वह्निरपि प्रत्यक्षसिद्धः, धूमोऽपि प्रत्यक्षसिद्धः, धूमवह्नोः व्याप्तिरपि प्रत्यक्षसिद्धा। तेन यत्र धूमो दृष्टः तत्र वह्निरप्यस्ति इत्यनुमानं दृष्टानुमानं तत्। परन्तु यत्र तथा कर्तुं न शक्यते। यथा गुणत्वात् वायौ अनुभूयमानः विलक्षणस्पर्शः क्वचिदाश्रितः गुणत्वात्। यत्र यत्र गुणत्वं तत्र तत्र क्वचिदाश्रितत्वम्, अर्थात् किञ्चित् द्रव्याश्रितत्वम् इति व्याप्तिं गृहीत्वा इतरबाधसहकृतात् सः यद्द्रव्यं यत्किञ्चित् भासते तद्द्रव्यं किञ्चित् द्रव्यत्वेन न सिद्ध्यति, अपि तु अष्टद्रव्यातिरिक्तद्रव्यत्वेन सिद्ध्यति। अयं विशेषः। यद्यपि क्वचिदाश्रितः इति साध्यं तावत् किञ्चित् द्रव्याश्रितत्वम् इति भासते। किञ्चित् द्रव्यं तत्र साध्यत्वेन सिद्ध्यति। साध्यं किञ्चित् द्रव्यं भवति। यद्यपि साध्यं किञ्चित् द्रव्यं भवति, परन्तु किं सिद्ध्यति इत्युक्ते अष्टद्रव्यातिरिक्तद्रव्यं सिद्ध्यति। किमर्थमिति चेत्
तत्र इतरेषां द्रव्याणां तत्र बाधः वर्तते। इतराणि द्रव्याणि कानिचिदपि तत्र स्वीकर्तुं शक्यते। पृथिवी न अयम् इदं द्रव्यं पृथिवी भवितुं नार्हति गन्धाभावात्। इदं द्रव्यं ते तेजः भवितुं नार्हति स्पर्शस्य उष्णत्वाभावात्। इदं द्रव्यं जलं न भवितुमर्हति स्पर्शस्य शीतत्वाभावात्। इदं द्रव्यम् एवं रीत्या इतर इतर इतराणि आकाशादीनि द्रव्याणि न भवन्ति अस्पर्शत्वात्, तेषां स्पर्शाभावात्। एवञ्च अष्टद्रव्यातिरिक्तद्रव्यत्वं तस्य द्रव्यस्य सिद्ध्यति। एवञ्च साधनकाले अष्टद्रव्यातिरिक्तद्रव्याश्रितः इति न साध्यते, किञ्चित् द्रव्याश्रितः इत्येव साध्यते। परन्तु सिद्धिकाले परिशेषानुमानेन अष्टद्रव्यात् परिशेषानुमान सहकृतात् अनुमानात् अष्टद्रव्यातिरिक्तद्रव्याश्रितत्वं सिद्ध्यति। तेन द्रव्यविशेषे एव सिद्ध्यति। एवञ्च स्पर्शः क्वचिदाश्रितः इति प्रतिज्ञा तादृशप्रतिज्ञया निगमनं तावत् अष्टद्रव्यातिरिक्तद्रव्याश्रितः इत्येव सिद्ध्यति। एवञ्च अत्र पूर्वमेव बाधावतारात् सामान्यतो दृष्टं तत्र प्रतीत्यर्थपरिवसानात् केवलव्यतिरेकी इत्यभ्युपगमात्। एवञ्च अत्र अनुमानेन सामान्यतो दृष्टानुमानेन एवं रीत्या वायुः यः सिद्ध्यति तस्य वायुरिति नाम वायुरिति प्रसिद्धिस्तावत् आगमेन वायुरिति प्रसिद्धिस्तावत् तत्तस्माद् आगमिकम् इत्युक्तम्। एवञ्च अनुमानेन या अनुमितिर्जाय उत्पाद्यते तस्याम् अनुमितो अयं वायुः इति न सिद्ध्यति। विलक्षणस्पर्शः अनुभूयमान विलक्षणस्पर्शः अष्टद्रव्यातिरिक्त द्रव्याश्रितः इति सिद्ध्यति। तादृश अष्टद्रव्यातिरिक्तद्रव्याश्रितत्वे सिद्धे तादृशं द्रव्यं वायुः इति तावत् वायुसंज्ञा तावत् अनुमानेन आगमेन भवति। एवञ्च आगमादिना वायुरिति प्रसिद्धः इति संज्ञा तावत् आगमिकी इति अनेन सूत्रेण उक्तम्। एवञ्च वायुत्वमपि नानुमीयते, वायुसंज्ञापि नानुमीयते, अपि तु अष्टद्रव्यातिरिक्तद्रव्यत्वमेव अनुमीयते। अष्टद्रव्यातिरिक्तद्रव्यमेव साध्यते, तदेव अनुमानस्य विषयः। वायुरिति तु संज्ञा आगमसिद्धः संज्ञा आगमसिद्धा संज्ञा इत्येवं तस्मादागमिकम् इत्युक्तम्। तदुत्तरं सूत्रं यदस्ति संज्ञा कर्म तु अस्मद्विशिष्टानां लिङ्गम्, इदं सूत्रम् उभयथा व्याख्यातं दृश्यते। एकं व्याख्यानं तावत् पूर्वमेव मया उक्तं, संज्ञा कर्म तु अस्मद्विशिष्टानां लिङ्गम्। वायुप्रकरणं उपस्कारसूत्रे विवृतौ उपस्कारभाष्येऽपि स्पष्टमेव एवं व्याख्यातं, वायुप्रकरणं समाप्य वायुसंज्ञा अपि इत्यागमस्य सर्वज्ञप्रणीतत्वम् उपादयन् औपोद्घातिक कर्म कर्म ईश्वर प्रकरण आरिप्समानः आह। सूत्रद्वयेन ईश्वरस्य विषये उच्यते इति व्याख्यातम् उपस्कारकारेण।
कथं व्याख्याति इत्युक्ते तुशब्दः एवञ्च स्पर्शादिलिङ्गव्यवच्छेद पूर्वं स्पर्शलिङ्गेन वायुः साधितः इदानीं संज्ञा प्रकरणम् आगतं खलु संज्ञा वैदिकी संज्ञा या भवति एवञ्च यत् कर्म कर्म इत्युक्ते आकाशादिरूपम् कार्यम् अर्थात् क्षित्यङ्कुरादिकं कार्यं संज्ञा इत्युक्ते वैदिकी वैदिकी संज्ञा कर्म क्षित्यङ्कुरादिकं कार्यम् अर्थात् वेदादिरचनमपि स्वीक्रियताम् एतत्तु प्रकरणगतमस्ति प्राकरणिकम् एतत् एतत्तु पूर्वप्रकरणं समाप्य उत्तरप्रकरणे अस्मद्विशिष्टानाम् अस्माकमपेक्षया विशिष्टानाम् ईश्वरादीनां महर्षीणां सत्त्वे लिङ्गम् अनुमानम् एवञ्च संज्ञा नाम वैदिकादिसंज्ञा कार्यं नाम क्षित्यादिकम् तदुभयम् अस्मद्विशिष्टानाम् ईश्वरमहर्षीणां सत्त्वे लिङ्गम् उपस्कारभाष्यस्य अन्तिमवाक्यं पठन्तु अस्मद्विशिष्टानाम अस्मद्विलक्षणानाम् इत्यर्थः जीवविलक्षणानाम् ईश्वरसमहर्षीणां सत्त्वे लिङ्गम् इत्यर्थः इति ईश्वरप्रकरणम् एतत् इति व्याख्यानम् तत्र विवृतिव्याख्याने तावत् अन्यथा व्याख्यातम् आगमस्य कथं प्रामाण्यम् इत्यतः अस्मदपेक्षया विलक्षणानाम् ईश्वरादिना निर्मित संज्ञादिकं क्रियते तस्मात् संज्ञा नाम वायुवराह यववेतसादि संज्ञाः अर्थात् याः संज्ञाः लोके दृश्यन्ते ताः संज्ञाः ईश्वरकृताः संज्ञाः ईश्वरसङ्केतः इत्युच्यते खलु कर्म कार्यं चित्तङ्कुरादिकम् एतदुभयम् अस्मद्विशिष्टानाम् अस्मत्तो विशिष्टानां विलक्षणानाम् अर्थात् विलक्षणकार्यं कर्तुं समर्थानां सर्वज्ञैश्वर्यसम्पन्नानाम् ईश्वरमहर्षीणां लिङ्गम् अनुमापकम् एवञ्च ईश्वरादि सिद्धौ महर्षीणां अपि सिद्धौ एतदेव लिङ्गम् एवञ्च ते एव संकेतकाराः ईश्वरादयः संकेतं कुर्वन्ति तद्वारा एषा संज्ञा प्राप्ता इत्येवं रूपेण अनुमानकथा ईश्वरादीनां विषये अनुमानं प्रमाणं दर्शयति तद्वारा तद्वचनत्वात् इदं सर्वं प्रमाणम् इत्येवं रूपेण व्याख्यानं कृतं द्वाभ्यां व्याख्याकाराभ्यां परन्तु विलक्षणं किञ्चित् व्याख्यानम् अत्र दृश्यते तत् सम्यक् स्यादिति अहं चिन्तयामि द्वितीयं सूत्रं प्रवर्तते प्रवृत्तत्वात् संज्ञाकर्मणः अत्र यदा गतं मया तदानीं स्पष्टं दृश्यते संज्ञाकर्मणः इत्येकवचनं दृश्यते अत्र पूर्वस्मिन् सूत्रे संज्ञा कर्म तु अस्मद्विशिष्टानां लिङ्गम् इति सूत्रे संज्ञा इत्येकं पदं कर्म इत्यपरं पदम् इति स्वीकृत्य व्याख्यातं सूत्रकाराभ्याम् एवं संज्ञा इत्युक्ते वायुवादिसंज्ञाः नाम नामकरणम् इत्यर्थः कर्म इत्युक्ते क्षित्यङ्कुरादिकार्यम् अस्मद्विशिष्टानाम् अस्मद्विलक्षणानाम् ईश्वरादीनां महर्षीणां लिङ्गम् इति तत्र उक्तम् परन्तु संज्ञाकर्मणः इति उपरिष्ट अग्रिमसूत्रे संज्ञाकर्मणः इत्येकवचनं सूक्तम् एक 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 समस्तत्वेन स्वीकृतमस्ति संज्ञाकर्मणः संज्ञाकर्म इत्येकम् एवञ्च संज्ञाकर्मणः प्रत्यक्षप्रवृत्तत्वात् इति दृश्यते संज्ञा च तदनन्तरम् उपस्कारसूत्रकारेण किं कृतं भाष्यकारेण अत्रापि संज्ञा च कर्म च इति समाहारद्वन्द्वात् एकवद्भावः संज्ञा इत्येकं संज्ञाकरणम् अनन्तरं कर्म कार्यम् अर्थात् क्षित्यङ्कुरादिकं तद्वयं स्वीकृत्य एकवद्भावः जातः तद्वयं पृथक् पृथक् न समाहारद्वन्द्वं स्वीकृत्य एकवद्भावः कृतः अतः संज्ञाकर्म इति एकवचनं युज्यते संज्ञाकर्मणः इत्येकवचनम् अन्यथा संज्ञाकर्मणोः इति स्यात् संज्ञाकर्म च इति पृथक् स्यात् पृथक् पदद्वयं स्यात् संज्ञाकर्मणोः इति स्यात् संज्ञाकर्मणः इति एकवचनं ज्ञायते अतः एकवचनं स्वीकृतं च किमर्थम् एकवचनम् इत्युक्ते संज्ञाकर्तुः जगत्कर्तुश्च अभेदसूचनार्थः इति तेन किञ्चित् व्याख्यानस्वारस्यं कृतम् एवञ्च स्वर्गापूर्वादयः शब्दाः
तेनैव कर्तुं शक्यन्ते ये यस्य स्वर्गापूर्वादयः प्रत्यक्षसिद्धाः। अतएव प्रत्यक्षप्रवृत्तत्वात् नामकरणं तावत् प्रत्यक्षेणैव कर्तुं शक्यते। प्रत्यक्षं यस्य दृश्यते तत्सैव नामकरणं कर्तुं शक्नोति, अन्यः कर्तुं न शक्नोति इत्यतः प्रत्यक्षप्रवृत्तत्वात् सर्गापूर्वादि विषयेषु प्रत्यक्षेणैव प्रवृत्तत्वात् संज्ञाकर्तुः ईश्वरस्य तत्सर्वं प्रत्यक्षसिद्धं सः संज्ञां करोति इत्येवं रूपेण प्रत्यक्षादि पिंडे पित्र यथा पिता पुत्रस्य दर्शनात् परं जननात् परं पुत्रं दृष्ट्वा संज्ञां करोति, तथा ईश्वरोऽपि वस्तूनि स्वयं प्रत्यक्षतः पश्यन् संज्ञां करोति इति प्रत्यक्षप्रवृत्तत्वात् संज्ञा कर्मणः। एवं कर्मापि चित्तङ्कुरादिषु प्रवृत्तिस्तावत् ईश्वरस्य प्रत्यक्षेणैव भवति इत्येवं रूपेण सर्वं प्रत्यक्षसिद्धमस्ति ईश्वरस्य इति तथा व्याख्यानं कृतम्। परन्तु एतद् एकमेव पदम् इति स्वीकृत्य मयापि चिन्तितं, भाष्यकारेण तृतीयेन भाष्यकारेण अन्यथैव व्याख्यातमस्ति। संज्ञाकर्म इत्येकं स्वीकृतं तेन। संज्ञाकर्मणः संज्ञाकर्म च इति नास्ति, कर्म इति चित्तङ्कुरादिकं कर्म इति नास्ति। संज्ञाकर्म तु अस्मद्विशिष्टानां लिङ्गम् इत्यस्य कोऽर्थः इति चेत् अत्र पश्यन्तु, तुशब्दः पक्षः व्यावर्त्यते, संज्ञाकर्म तु अस्मद्विशिष्टानां लिङ्गम्। अत्र विप्रतिपत्तिः कुत्र अस्ति इत्युक्ते स्पर्शेन अस्माभिः तदाश्रयस्य द्रव्यस्य अनुमानं कृतं। विलक्षणस्पर्शः क्वचिदाश्रितः स्पर्शत्वात् इति स्पर्श विलक्षणस्पर्शं प्रत्यक्षे पक्षीकृत्य तदाश्रयस्य द्रव्यस्य अनुमानम् अस्माभिः कृतं। तत्र विप्रतिपत्तिर्नास्ति, प्रबलेन अनुमानेन अनुमितिः सिद्ध्यते। किन्तु यद्द्रव्यं वायुअभिधानं तद् अभिधानं तत् अन्याभिधानं वा वायुः इति तस्य यत् अभिधानं तद् वायुरित्येव वा अन्यद्वा भवितुमर्हति इति संज्ञायां विप्रतिपत्तौ संज्ञा तु अस्माकं न कर्म। शास्त्रकाराणां तावत् शास्त्रकाराणां किं कार्यम् इति चेत् यद् लोकसिद्धं नास्ति तादृशं शास्त्रेण साध्यते, यद् लोकसिद्धमस्ति तद्विषये शास्त्रप्रवृत्तिर्न भवति। एतद् अत्यन्तं विशिष्टं व्याख्यानम् इति अहं चिन्तयामि। अस्मद्विशिष्टानां लिङ्गम् इत्यत्र संज्ञा तु अस्माकं कर्म न, संज्ञाकर्म तु अस्मद्विशिष्टानाम् अस्मत्तो विलक्षणानां खलु एतद् लिङ्गम्। एवञ्च सिद्धानां वस्तूनां परीक्षैव अस्मादशानां कर्म। शास्त्रकाराणां कर्म किं भवति? अस्मदिति जीवाः नोच्यन्ते, अस्मदिति शास्त्रकारः उच्यते। एवञ्च शास्त्रकारस्य कार्यं किम् इति चेत् परीक्षैव, वस्तूनां परीक्षैव अस्माकं कार्यं। संज्ञा तु अस्मद्विलक्षणैः लौकिकैरेव क्रियते। एवञ्च इदमस्ति इदं नास्ति इति परीक्षकैः प्रमाणे निर्णीते अर्थे लौकिकैः संज्ञाः क्रियन्ते। एवञ्च असाधारणो हि वस्तुधर्मः व्यपदेशनिमित्तं तन्निर्णयश्च न परीक्षकेभ्यः अन्यस्मात्, संज्ञा तु अन्यस्मादपि। एवञ्च संज्ञाकार्यं शास्त्रकार्यं नास्ति, लौकिकैः संज्ञा क्रियते। लौकिकैः संज्ञापिते अर्थे प्रमाणं कीदृशं, प्रमाणमस्ति वा न वा इति विचारमात्रं शास्त्रकारैः क्रियते। तस्मात् वायुः न सिद्धः इति नास्ति, वायुः लोकसिद्ध एव। अर्थात् लौकिकाः वायुरूपम् अर्थं जानन्ति, परन्तु स वायुरूपः अर्थः कथं सिद्धः, केन प्रमाणेन सिद्धः इत्येव अस्माकं कार्यम्। एवं संज्ञाकर्म न तु अस्माकम्, अस्मद्विशिष्टानां कार्यम् इत्येवं रीत्या संज्ञाकर्म तु अस्मद्विशिष्टानाम्, अस्माकं तु परीक्षाकर्म इव इत्येवं रीत्या विशिष्टं व्याख्यानं किञ्चित् कृतमस्ति। तेन ईश्वरप्रकरणमेव नास्ति एतत्।
एतत् प्रकरणं तावत् वायुविषये संज्ञा या कृता तद् लोकसिद्धा वर्तते, ईश्वरसङ्केतादिना सिद्धा वर्तते, शास्त्रकार्यं परीक्षैव, संज्ञाकर्म तु नास्माकम् अस्मद्विशिष्टानाम् इत्येवं रीत्या शास्त्रकारेण किञ्चित् अन्यदेव तत्र उक्तमस्ति इति भगवतः सूत्र अथापि अस्मद्विशिष्टानां योगिनां लिङ्गमिति सामान्य लोकसामान्यमिव आत्मनि मन्यते इति शैलीयं भगवतः सूत्रकारस्य। यथा वाति इति वायुः, स्पर्शते इति स्पर्शनः, प्राणिति इति अनेन प्राणः यथा विषयम् आख्यायते। स्पर्शादिभिर्लिङ्गैः द्रव्यं तावदनुमितं, तत् अस्माकं कार्यं। परन्तु तत् वायुरिति वा, स्पर्शनः इति वा, प्राणः इति वा, अपान इति वा, समान इति वा इत्यस्माकं कार्यं न, तद् अस्मद्विशिष्टानाम्। एवञ्च अर्थात् अस्माकम् अस्मत्शास्त्र विलक्षणशास्त्रकाराणां विषयः। अर्थात् अन्ये शास्त्रकाराः तत् कुर्वन्ति, ये शब्दार्थनिर्णयं कुर्वन्ति ते एव तत् कार्यं कुर्वन्ति, अस्माकं कार्यं न इत्यर्थः। एवञ्च वैशेषिकशास्त्रकार्यं न, वैशेषिकशास्त्रकार्यं केन प्रमाणेन कीदृशं द्रव्यं सिद्ध्यति इत्येव, तस्य नामकरणं कीदृशं करणीयमिति तद् अन्यशास्त्राणां कार्यम्, अस्मद्विलक्षणानां कार्यम् इत्येवं सूत्रकारेण उक्तम्। अत्र ईश्वरप्रकरणमेव नास्ति इति एतद् व्याख्यानं मम इष्टं व्याख्यानं जातम्। अत एव अग्रे प्रत्यक्षप्रवृत्तत्वात् संज्ञाकर्मणः इत्यपि युज्यते। पश्यन्तु, संज्ञाकर्मणः इत्यस्य अर्थः संज्ञारूपकर्मणः इत्यर्थः। तदर्थम् एकवचनं प्रवृत्तं तत्र। संज्ञारूपं यत् कर्म, संज्ञा अस्मद्विशिष्टैरपि क्रियते इति कुतः इत्येतत् प्रतिपत्तव्यम् इति चेत्, प्रत्यक्षं खलु अद्यतनापि संज्ञा अद्यतनाः अपि संज्ञां कर्तुं प्रवर्तन्ते किमत्र अनुमानेन। एवञ्च तत्र प्रत्यक्षप्रवृत्तत्वात् संज्ञाकर्मणः इत्युक्ते संज्ञाकर्मणः, संज्ञाकरणं यदस्ति, नामकरणं यदस्ति, संज्ञाकरणं नाम नामकरणं। वस्तूनां नामकरणं तावत् वस्तुषु दृष्टाः ये असाधारणधर्माः भवन्ति, प्रत्यक्षसिद्धाः धर्माः, तान् पुरस्कृत्य अयं श्वेतः, अयं कृष्णः इत्येवं रूपेण तादृशगुणधर्मैः संज्ञाकर्म क्रियते। तत् अस्मद्विशिष्टैः कर्तुं शक्यं। वयं किमर्थं तत्र, वयं तावत् वस्तु परीक्षायां रताः, न तु वस्तु संज्ञापरीक्षायां रताः। एवञ्च प्रत्यक्षसिद्धधर्मद्वारा संज्ञाकर्मणः प्रवृत्तत्वात् अस्मद्विशिष्टाः जनाः एव तत् कर्तुं शक्नुवन्ति, अस्मद्विलक्षणाः एव कर्तुं शक्नुवन्ति। वयं तु सूक्ष्मेक्षिकाः शास्त्रकाराः, अस्माकं तावत् वस्तुनि प्रमाणसिद्धे वस्तुनि अस्माकं नैर्भर्यं न तु संज्ञायाम् इति शास्त्रकारस्य सूक्ष्मा काचित् दृष्टिः अत्र दर्शिता वर्तते इति व्याख्यानमेव, एतत् सूत्रद्वय व्याख्यानमेव समुचितम् इति मे भाति। अतएव सूत्राणि साक्षात् व्याख्यातव्यानि, नाना व्याख्याकाराः नानारीत्या व्याख्यान्ति, परन्तु सूक्ष्मेक्षकया तत्र व्याख्याने क्रियमाणे यत् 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 न्याय्यं भवति, योऽर्थः न्याय्यो भवति, सोऽर्थः अत्र स्वीकर्तव्यः। संज्ञाकर्म इत्येकं पदं स्वीकृत्य संज्ञाकर्म तु अस्मद्विशिष्टानां लिङ्गं प्रत्यक्षप्रवृत्तत्वात् संज्ञाकर्मणः इति साक्षात् वायुप्रकरणे एव सूत्रद्वयम् अन्तर्भाव्य व्याख्यानमेव समुचितं, न तु पृथक् प्रकरणम्, अत्र पृथक् प्रकरणकरणम् अत्र समुचितं नास्ति इति अत्र वायुपरीक्षा समाप्ता भवति। अतएव अत्र पृथिव्यप्तेजो वायुराकाशं मध्ये ईश्वरः कथं समायातः इति प्रश्नस्य समाधानं प्राप्तम्। सूत्रद्वयेन मध्ये ईश्वरः समानीतः व्याख्याकारैः, अन्ये व्याख्याकारैः। मध्ये ईश्वरस्य अपेक्षा नास्ति, सूत्रद्वयं वायुप्रकरणान्तर्गतमेव सूत्रद्वयं। तदनन्तरम् आकाशं सिद्धं। तद् 20तमे सूत्रे
आकाशस्य विषये विचारः आरभ्यते। तस्मात् एवं व्याख्यानमेव समुचितम् इति अस्माकं भाति। अत्र किञ्चित् एतत् PDF भवान् प्रेषयितुं शक्नोति वा? हा, एवम् एवम्। एतत् वयं प्रेषयिष्यामः। एतत् PDF वयं प्रेषयिष्यामः भवतां कृते। अथ आकाशे किं लिङ्गं किं प्रमाणमिति चेत् निष्क्रमणं प्रवेशनमिति आकाशस्य लिङ्गम्। एवञ्च वस्तूनि निष्क्रामन्ति निष्क्रामन्ति प्रविशन्ति च इति दृष्टमस्माभिः। वस्तूनि एकस्मात् दिशः प्रविशन्ति, अन्यस्याः दिशः निष्क्रामन्ति च। एवञ्च प्रवेशन निष्क्रमणेन यथा गृहान्तर्भागे कश्चन प्रविशति एवं अन्यस्मिन् भागे सः निष्क्रामति, अन्यस्मात् भागात् निष्क्रामति इति चेत् किं तत्र ज्ञातं भवति? एकस्मिन् भागे प्रविशति, अन्यस्मात् भागात् निष्क्रामति। तर्हि किं ज्ञायते? गृहं तावत् मध्ये छिन्नमस्ति, गृहमध्ये रन्ध्रमस्ति इति ज्ञायते। गृहमध्ये कश्चन अवकाशो वर्तते, रन्ध्रमस्ति, अत एव सः एकस्मिन् भागे प्रविश्य अपरस्मात् भागात् निष्क्रामति। एवमेव मणौ मध्ये सूत्रं गच्छति अन्तः, अपरस्मात् भागात् सूत्रं निर्गच्छति। तेन किं ज्ञायते? मणिमध्ये किञ्चित् छिद्रमस्ति इति ज्ञायते। तत् छिद्रद्वारा सूत्रं प्रविशति, बहिर्निष्क्रामति च। एवञ्च छिद्रं तत्र ज्ञायते, रन्ध्रं ज्ञायते। एवमेव आकाशकुहरेऽस्मिन् मूर्तद्रव्याणि यथा कथञ्चित् प्रविशन्ति निष्क्रामन्ति च इति यदि पश्यामः, सर्वत्र सञ्चरन्ति इति पश्यामश्चेत् एष सञ्चारः निष्प्रत्यूहः सञ्चारः। मध्ये तत्र सञ्चारस्य प्रतिबन्धो नास्ति। एष निष्प्रत्यूहः सञ्चारः किं ज्ञापयति इत्युक्ते तत्र अवकाशोऽस्ति ज्ञापयति। एवञ्च अवकाशः एव आकाशम्, अवकाशप्रदः एव आकाशरूपं द्रव्यम् इत्येवं रूपेण आकाशं सिद्धम्, आकाशे लिङ्गम्। एवञ्च वस्तूनां, मूर्तवस्तूनां निष्प्रत्यूहः सञ्चारः, निष्क्रमणं प्रवेशनमिति निष्प्रत्यूहः सञ्चारः एव आकाशस्य सिद्धौ स्थापने लिङ्गम् इति सूत्रकारस्य अभिप्रायः। वस्तुतः एतत् पूर्वपक्षः। सांख्यानां मते एवम् उच्यते। सांख्याः आकाशं कथं परिकल्पयन्ति इत्युक्ते वस्तूनि निष्प्रत्यूहं सञ्चरन्ति, तेन अवकाशप्रदं किञ्चित् तत्त्वं तत्र अपेक्षितं भवति, तद् आकाशम् इत्युच्यते। आकाशं भूतेषु एकं तत्त्वं, तत् पञ्चभूतेषु अङ्गीक्रियमाणं तत्त्वं, तत्तावत् अवकाशप्रदत्वेन स्वीक्रियते। एवञ्च एवं भवति आकाशम्। आकाशो अवकाशं ददातीति। तदलिङ्गम् इति निराकरणम्। तदलिङ्गम् एकद्रव्यत्वात् कर्मणः। अत्र सूत्रकारस्य किञ्चित् निराकरणम् एवमस्ति। तत् लिङ्गं भवितुं नार्हति। अन्यस्य वस्तुनः यत् कर्म, तत् आकाशस्य लिङ्गं कथं भवितुमर्हति? यदि विमानम् एकस्मात् प्रदेशात् निष्क्रम्य प्रदेशान्तरं प्रविशति, तर्हि विमानस्य तत्र प्रवेशे निष्प्रत्यूह सञ्चारेण निष्प्रत्यूहेन सञ्चारेण तदा विमानस्य कर्मणा किम् ऊहितुं शक्यते अस्माभिः? मध्ये तत्र अन्यत् मूर्तद्रव्यं विघ्नकरं नास्ति इति सम्पादयितुं शक्यते। अन्यत्
विघ्न संपादकं किंचित मध्ये मूर्तद्रव्यं नास्ति अतएव संचरति इति वक्तुं शक्यते। एवञ्च प्रतिबन्धाभावः कल्पितः, मूर्तद्रव्याभावः तावत् सिद्धः इत्येकम्। द्वितीयं किं सिद्धति? कर्म यदि क्रिया तद् आश्रयीभूतं किञ्चित् विमानम् अपेक्षितं भवति। कर्मणः कर्मद्वारा अस्माभिः आश्रयीभूतं किञ्चित् द्रव्यमस्ति, समवायिकारणत्वेन द्रव्यमस्ति इति अङ्गीकर्तुं शक्यते। अत्र कथम् आकाशं सिद्ध्यति? यतः यत् कर्म विमानस्य तत् समवायिरूपेण आश्रयीभूतं तावत् द्रव्यं विमानम्, कर्म तावत् एकद्रव्यनिष्ठं, तस्मात् द्रव्यान्तरनिष्ठम् इति वक्तुं न शक्यते। यदि कर्म द्रव्यद्वयनिष्ठं स्यात् तर्हि विमानम् एकम् आश्रयः, आकाशमपि आश्रयान्तरम् इति वक्तुं शक्यते। परन्तु कर्म तावत्, क्रिया तावत् एकनिष्ठा, एकद्रव्यनिष्ठा। एवञ्च एकद्रव्याश्रयत्वात् कर्मणः क्रियायाः विमानादिरूपं द्रव्यम् एकमूर्तद्रव्यमेव सिद्ध्यति। मूर्तद्रव्य यतः तत् संचरति तत्र प्रतिबन्धो नास्ति, मूर्तद्रव्यान्तरं नास्ति इत्यपि सिद्ध्यति। परन्तु द्रव्यान्तरं किञ्चित् अस्ति इति कथं सिद्ध्यति? तस्मात् एतत् लिङ्गं न भवितुमर्हति। एवञ्च दोषः अत्यन्तं सूक्ष्मः अस्ति। केन किं साध्यते भवद्भिः? क्रियया तदाश्रयीभूतं किञ्चित् द्रव्यं साधयितुं शक्यं, परन्तु तदनाश्रयीभूतं किञ्चित् द्रव्यं साधयितुं न शक्यते। किं साधयितुं शक्यं? कस्यचित् प्रतिबन्धस्य प्रतिबन्धकीभूतस्य द्रव्यस्य अभावः साधयितुं शक्यते। स तु अभावसिद्धः, न तु आकाशम्। एवञ्च तदलिङ्गम् एकद्रव्यत्वात् कर्मणः। भवद्भिरुक्तं यत् या क्रिया, निष्क्रमणादिक्रिया, सञ्चारक्रिया, सा च एकद्रव्याश्रिता वर्तते इत्यतः समवायिरूपेण एकं द्रव्यं सिद्ध्यति, न तु आकाशं सिद्ध्यति। नैव असमवायिकारणरूपेण आकाशं भवति इति चेत् मूर्खत्वम्। असमवायिकारणत्वेन केवलं गुणः क्रिया च स्वीकृते, न तु द्रव्यम्। एवञ्च असमवायिकारणत्वेन सिद्ध्यन्नपि गुणो वा क्रिया वा सिद्ध्यति, न तु आकाशं द्रव्यरूपं न सिद्ध्यति। तर्हि कारणान्तर अनुक्लृप्ति वैधर्म्याच्च कारणान्तर लक्षणं तत्र अस्ति इति वक्तुं न शक्यते। असमवायिकारण लक्षणं तत्र नायाति। अथ वक्तव्यम् असमवायिकारणं नास्ति, निमित्तकारणं भवति इति। परन्तु निमित्तं किं भवति? निमित्तं तावत् नापेक्षितमेव। कस्यचित् वस्तुनः सञ्चारस्य निमित्तं किं? प्रतिबन्धाभावः। प्रतिबन्धकाभावश्च सिद्ध्यति। प्रतिबन्धकाभावः स्वीक्रियते एव, तत् अभावरूपः। द्रव्यं किमर्थं सिद्ध्यति? तस्मात् आकाशे अनुक्लृप्तिर्नाम लक्षणं, कारणान्तरं नाम निमित्तकारणं वा असमवायिकारणं वा, तस्य अनुक्लृप्तिः लक्षणं, तदपि वैधर्म्याच्च, तदपि नास्ति आकाशे। तस्मात् समवायिकारणत्वेन वक्तुं न शक्यते, असमवायिकारणत्वेन वक्तुं न शक्यते, निमित्तकारणत्वेन वक्तुं न शक्यते। तर्हि किमिति आकाशम् अत्र सिद्ध्यति? तस्मात् तदपि न सिद्ध्यति। संयोगात् अभावः कर्मणः। दृश्यते आकाशे पक्षिकाण्डादीनां सञ्चरणं चेत् मूर्तसंयोगेन वेगगुरुत्वादेः प्रतिबन्धात् कर्मणः अभावः अनुत्पादः, न तु आकाशाभावात् तस्य व्यापकत्वात्। तस्मात् आकाशान्वयो अन्यथा सिद्ध एव, नाकाशनिमित्ततां साधयति। एवञ्च आकाशान्वयः तत्र अन्यथा सिद्ध एव। आकाशं विनापि मूर्तद्रव्यं अन्यस्य द्रव्यस्य अभावे मूर्तद्रव्यं सञ्चरत्येव। आकाशं किमर्थं तदर्थम्? एवञ्च आकाशम् अवकाशप्रदत्वेन सिद्धम् इति साङ्ख्यानां मतं सम्यक् न। आकाशं तावत् मूर्तद्रव्यं न भवति इति सत्यं। तत्र यथा मूर्तद्रव्ये तत्र संघातः भवति,
प्रमाणो अर्थसंघातो भवति तथा अर्थसंघातो नास्ति इत्यतः अवकाशप्रदत्वं तस्य स्वभावः। परन्तु सञ्चरणे आकाशं कारणं नास्ति। तदर्थम् एतत् सूक्ष्मो विषयः। अन्यवस्तूनां सञ्चरणे आकाशं कारणम् इति अङ्गीकर्तव्यम्। अन्यवस्तूनां सञ्चरणे का दिक्कारणं न तु आकाशम्। आकाशं तावत् शब्दाश्रयत्वेन सिद्धं द्रव्यं, न तु अवकाशप्रदत्वेन सिद्धं द्रव्यं। तत्स्वभाव एव आकाश अवकाश अवकाशः तस्य स्वभावः। अर्थात् यतः घनीभूतं द्रव्यं नास्ति नास्ति तत्र सर्वाणि द्रव्याणि सञ्चरन्ति आकाशे। तावता आकाशस्य निमित्तत्वं नास्ति, अन्यथा सिद्धं तत्। एवञ्च कदाचित् कर्मणः अभावः कदा भवति इत्युक्ते संयोगात्। मूर्तद्रव्यस्य प्रतिबन्धः यदा भवति, इदानीं पश्यन्तु, अत्र मम एतद् द्रव्यं न सञ्चरति। किमर्थम् इत्युक्ते अत्र संयोगात्। मूर्तद्रव्यस्य संयोग एव प्रतिबन्धकः। प्रतिबन्धकारणेन अत्र मम सञ्चारो नास्ति अन्यस्य, अन्यथा सञ्चारो भवत्येव। आकाशः तत्र अस्ति इत्युक्ते आकाशः तत्र अन्यथा सिद्ध एव, तत्र निमित्तत्वमेव नास्ति। दिशः निमित्तत्वमस्ति, तस्यां दिशि प्रवर्तते, दिशः निमित्तत्वमस्ति। कालस्य निमित्तत्वमस्ति, कालदिशोः निमित्तत्वमस्ति, न तु आकाशस्य निमित्तत्वम्। तस्मात् आकाशस्य निमित्तत्वं नास्ति इति एतेन साधितम्। एवं सांख्यमतस्य निराकरणात् परं कारणगुणपूर्वकः कार्यगुणो दृष्टः। तर्हि कथम् आकाशं साधनीयम्, आकाशसिद्धिः कथं भवति इत्युक्ते एष नियमः अत्र आनीतः। कार्यगुणपूर्वकः कारणगुणपूर्वकः कार्यगुणः। कार्ये गुणः यदि दृश्यते, पृथिव्यादिद्रव्येषु घटादिषु ये गुणाः दृश्यन्ते ते गुणाः कारणगुणाः भवन्ति। यथा घटे यद् पटे यद्रूपं नीलरूपं तत् तन्तौ वर्तते। पटगतं रूपं तन्तुगतरूपेण सिद्ध्यते। तस्मात् कार्यगुणः पटगतरूपं कार्यगुणः कारणगुणपूर्वकः। कारणे तन्तौ यः गुणः तद्गुणपूर्वकः तद्गुणकार्यम् इत्यर्थः। एवञ्च कार्यगुणः कारणगुणस्य कार्यम्। कारणे यदि नीलरूपं नास्ति, तन्तौ यदि नीलरूपं नास्ति, तर्हि पटेपि नीलरूपं न भवति। एवञ्च पटे नीलरूपं कारणगुणपूर्वकं, तन्तु मध्ये यः नीलरूपं तद् नीलरूपं तत्र कारणम्, असमवायिकारणम् इति लोके दृष्टम्। एवञ्च तादृशं कार्यं नोपलभ्यते यत्र तत्र कारणगुणपूर्वकः शब्दः स्यात्। शब्दोऽपि विशेषगुणः जातिमत्वे अस्ति। बाह्यैक एक इन्द्रियमात्रग्राह्यत्वात् रूपादिवत्। तथा च तादृशं कार्यं नोपलभ्यते यत्र कारणगुणपूर्वकः शब्दः स्यात्। पश्यन्तु, शब्दस्तावत् रूपादिवत् विशेषगुणः। यथा पृथिव्यादिषु रूपं विशेषगुणः तथा शब्दोऽपि विशेषगुणः इति। यतः बाह्य एकेन्द्रियग्राह्यत्वम् अस्ति, जातिमत्वम् अस्ति। जातिमत्वे अस्ति बाह्य एकेन्द्रियग्राह्यत्वं विशेषगुणस्य लक्षणम्। तर्हि इदानीं नीलरूपादिकं तावत् कथम् उत्पद्यते, घटादिषु कथं जायते इति चेत् तन्त्वादिकारणे विद्यमानं रूपं तत्कार्ये अपि तत्कार्ये रूपादिकं जनयति इति उक्तम्। परन्तु शब्दो न तादृशः। किमर्थमिति चेत् शब्दः तादृशो न दृष्टः। केवलं शब्दरूपविशेषगुणः कारणगुणपूर्वकत्वेन कुत्रापि न लक्षितः। एवञ्च एतादृशः शब्दः कारणगुणपूर्वको न दृष्टः यादृशः शब्दः, तादृशः शब्दः क्वचिदाश्रितः, अर्थात् क्वचित् किञ्चित् कारणकः गुणत्वात् इति अनुमानेन अस्माभिः
शब्दाश्रयत्वेन किंचित विलक्षणं किंचित द्रव्यं स्वीकर्तव्यम् अन्यथा कथं शब्दः सिद्ध्यति कार्यान्तर अप्रादुर्भावाच्च शब्दः स्पर्शवताम् अगुणः एव च स्पर्शवन्ति यानि द्रव्याणि सन्ति पृथिव्यप्तेजो तेजो वायुरूपाणि द्रव्याणि तत्र शब्दः भवितुम् अर्हति किमर्थं तत्र शब्दश्चेत् यथा तत्र अन्ये विशेषगुणाः कारणगुणपूर्वकाः दृष्टाः तथा शब्दोऽपि कारणगुणपूर्वकः स्यात् परन्तु तथा शब्दः कारणगुणपूर्वकत्वेन न दृष्टः शब्दः उत्पन्नः साक्षात् श्रोत्रेण गृह्यते न तु तत्र कारणगुणेन तत्र शब्दो जायते एवञ्च तादृशः शब्दः विलक्षणस्पर्शः यः शब्दः अस्ति ततः सः पृथिव्यादीनां गुणो भवितुं नार्हति किमर्थं कार्यान्तर अप्रादुर्भावाच्च तत् कार्यान्तर प्रादुर्भावोऽपि नास्ति कारणगुणपूर्वकत्वमपि नास्ति तेन कारणेन स्पर्शवतां गुणः शब्द रूपादिवत् स्पर्शवतां गुणः इति वक्तुं नैव शक्यते यदा पृथिव्यादिचतुष्टयस्य गुणो न भवति कालादिषु विशेषगुण एव नास्ति काल दिक् आत्मा मनस् इति पंच चतुर्षु द्रव्येषु विशेषगुणो नास्ति शब्दस्य विशेषगुणत्वात् तेषु तस्य आश्रयत्वं वक्तुं न शक्यते पृथिव्यादिचतुष्टये कारणगुणपूर्वकत्वाभावात् कार्यान्तर अनुत्पादाच्च शब्दः तद्गुणः इति वक्तुं न शक्यते तस्मात् शब्दाश्रयत्वेन विलक्षण एव द्रव्यविशेषः अंगीकर्तव्यः स एव आकाशः परत्र समवायात् प्रत्यक्षत्वाच्च आत्मगुणो न मनोगुणः एवञ्च आत्मगुणत्वनिषेधोऽपि कृतः मनोगुणत्वनिषेधोऽपि कृतः अन्यकारणेन यथा आत्मगुणश्चेत् प्रत्यक्षसिद्धः भवेत् अन्त मनोगुणश्चेत् प्रत्यक्षसिद्धत्वं न स्यात् यदि मनसि तावत् कोऽपि गुणः प्रत्यक्षसिद्धो नास्ति अतः प्रत्यक्षत्वात् न मनोगुणः परत्र समवायात् न आत्मगुणः आत्मगुणश्चेत् आत्मनि समवेतत्वेन अनुभूयमानः स्यात् अहं शब्दवान् इति नास्ति तथा न अनुभूयते यथा अहं सुखी अहं दुःखी अहं ज्ञानी इति अहं जानामि इति भवति अहं शब्दामि इति स्यात् न भवति तथा तस्मात् शब्दः आत्मगुणोऽपि नास्ति परत्र समवायात् अन्यत्र समवाय संबंधेन आश्रयत्वम् अनुभूयते तस्मात् आत्मगुणत्वं नास्ति प्रत्यक्षतः अनुभूयमानत्वात् मनोगुणत्वं नास्ति दिक्कालयोः विशेषगुण एव नास्ति तर्हि किमपि अवशिष्टं किम् अष्टद्रव्यातिरिक्तम् एव द्रव्यं किञ्चित् वक्तव्यं तदेव आकाशं परिशेषात् लिंगम आकाशस्य परिशेषात् शब्दः क्वचिदाश्रितः गुणत्वाद् रूपादिवत् इति सामान्यतो दृष्टात् अष्टद्रव्यातिरिक्त द्रव्यसिद्धिः गुणश्चायं बाह्य एकेन्द्रियग्राह्य जातीयत्वात् रूपादिवत् अनित्यत्वे सति उपसमवेतत्वात् ज्ञानादिवत् अनित्यत्वं च साधयिष्यते परिशेषसिद्धस्य द्रव्यस्य अवयवकल्पनायां प्रमाणाभावात् नित्यत्वं सर्वत्र शब्दोपलब्धेः विभुत्वम् एवञ्च एतादृशस्य आकाशस्य कथं नित्यत्वं विभुत्वम् इत्युक्ते सर्वत्र शब्दः उपलभ्यते कंपनं सर्वत्र शब्दकंपनं सर्वत्र उपलभ्यते तथा सर्वत्र आकाशः अस्ति इति अंगीकृत्य आकाशस्य विभुत्वं सिद्धम् एतादृश अनुमान सिद्धस्य द्रव्यस्य अवयवकल्पनायां प्रमाणं नास्ति इत्यतः नित्यत्वं सिद्धम् एवञ्च आकाशं नित्यं विभु च इत्येवं रूपेण परिशेषात् एवञ्च अनेनैव अनुमाने नित्यत्वाय आकाश नित्यत्वाय आकाश विभुत्वाय पृथक् किञ्चित् अनुमानं न प्रवर्तते येन अनुमानेन धर्मी सिद्ध्यति यादृश धर्मिणि सिद्धे सर्वविधाः समस्याः परिहृताः भवन्ति तादृशमेव द्रव्यम् अनुमानेन सिद्ध्यति अतः धर्मिग्राहक मानस्य इदं सामर्थ्यम् ईश्वरः क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वादिति कार्यत्वानुमानेन ईश्वर सिद्ध्यति
अस्तु क्षित्यङ्कुरादि कर्तृत्वेन सिद्ध्यन् ईश्वरः अस्मदादिष्वेव एकः एकः इति तादृशः भवतु किं तत्र तस्य सर्वव्यापित्वं सर्वज्ञत्वं सर्वकर्तृत्वं किमर्थम् अङ्गीकर्तव्यम् इति चेत् यदि तथा न स्यात् तर्हि अस्मदादिवत् सः अज्ञः स्यात् तर्हि सर्वं कर्तुं समर्थः कः कथं स्यात् इति सर्वकर्तृत्वेन सिद्ध्यन् ईश्वरः सर्वज्ञत्वेन सर्वकर्तृसमर्थत्वेन सर्वसमर्थत्वेन सर्वव्यापित्वेन एव सिद्ध्यति अन्यथा तत्सर्वं कर्तुं सः समर्थो न स्यात् इति समस्यानां सर्वसमस्यानां परिहारकत्वेनैव इदम् अनुमानं प्रवर्तते इत्यतः यदा च एतादृशं धर्मिग्राहकमानं प्रवर्तते तदा सर्वगुणसहितं द्रव्यमेव साधयति अतएव शब्दः क्वचिदाश्रितः अष्टद्रव्यातिरिक्तद्रव्याश्रितः इति सिद्ध्यद्रव्यं न तु इतरद्रव्यवत् मूर्तद्रव्यम् अपि तु विभु सर्वत्र वर्तते किमर्थं आकाश शब्दाश्रयत्वेन सिद्ध्यद्रव्यं यदि क्वचिदेव स्यात् तर्हि अन्यत्र कथं शब्दः इति प्रश्नः स्यात् यतः शब्दः सर्वत्र अनुभूयते अतः इदम् आकाशमपि सर्वत्र अस्ति इति विभुत्वं तस्य स्वीक्रियते यदि च इदं द्रव्यम् अनित्यं स्यात् तर्हि कालान्तरे द्रव्य शब्दस्य उपलब्धिर्न स्यात् यदि च इदं द्रव्यम् अनित्यं स्यात् तर्हि तस्य अवयवाः अपि भवेरन् यदि अवयवाः तर्हि तस्य उत्पत्तिः नाशः सर्वम् अङ्गीकर्तव्यं स्यात् गौरवं स्यात् इति गौरववारणाय अनुमानेन सिद्ध्यद्रव्यं नित्यं विभु च सिद्ध्यति तदेव आकाशम् इति धर्मिग्राहक प्रमाणेन सिद्ध्यत् द्रव्यविशेषः नित्यः विभुश्च सिद्ध्यति इति शास्त्रकाराणाम् अभिप्रायः द्रव्यत्व नित्यत्वे वायुना व्याख्याते शब्दलिंगस्य द्रव्यस्य द्रव्यत्व नित्यत्वे अतिदेशेन साधयन्नाः अद्रव्यवत्वात् यथा वायोः नित्यत्वं तथा आकाशस्यापि गुणवत्वात् यथा वायोः द्रव्यत्वं तथा आकाशस्यापि गुणवत्वात् वायुः द्रव्यमिति यथा सिद्धम् आकाशस्यापि द्रव्यत्वं सिद्धम् तत् गुणत्वं न भवति यथा गुणवत्वात् यद् गुणवान् सः तु गुणो न भवति क्रियादिकं न भवति अपि द्रव्यमेव भवति नित्यत्वं कथं सिद्धम् इति चेत् वायोस्तावत् वायुपरमाणोः वायुः नाम वायुपरमाणोः द्रव्यान्तराश्रितत्वं नास्ति द्रव्यान्तराश्रितत्वं नास्ति तथा वायुपरमाणोः नित्यत्वं सिद्धं तथा आकाशस्यापि द्रव्यान्तराश्रयत्वं नास्ति अद्रव्यत्वम् अस्ति तस्मात् आकाशमपि नित्यं वायुना सर्वोपि वायुः नित्यः नास्ति अपि तु वायुप्रमाणेव नित्यः यथा वायुपरमाणोः नित्यत्वम् अनुमानेनैव सिद्धं तथा आकाशस्यापि अनुमानप्रमाणेनैव सिद्धं परन्तु वायुस्तावत् नाना इति अङ्गीकृतम् इति चेत् तत्त्वं भावेन अस्य आकाशस्य एकत्वं यदस्ति तत्तु भावेन यथा सत्तायाः एकत्वं स्वीकृतं तथा यथा सर्वत्र अनुगत प्रत्यय व्यवहार निर्वहणाय यथा एका सत्ता स्वीकृता तथा आकाशमपि एकं स्वीकृतं किमर्थं नानात्वम् आकाशस्य तत्र वायूनां तावत् नानावायूनां परस्परसङ्घातो दृष्टः परस्परसङ्घातेन तत्र चक्रवातादिकं दृष्टं चक्रवातादिर्वहणार्थं वायवः स्वीकृताः परन्तु आकाशे तावत् तथा न किमपि सिद्धं तस्मात् आकाशम् एकमेव सिद्धं चेदपि चिन्ता नास्ति यथा सत्तायाः एकत्वम् अङ्गीकृतं तथा आकाशस्यापि नानात्वं निराकृत्य एकत्वमेव स्वीकृतम् शब्दलिङ्गाविशेषात् विशेषलिङ्गाभावाच्च ननु अनुगतप्रत्ययमहिम्ना सत्तायाः एकत्वं सिद्धम् इदं सत् इदं सत् इदं सत् इति नानावस्तुषु सदाकारक प्रतीतिः या वर्तते
इदं भवति इदं भवति इदं भवति इति भवतीत्याकारक प्रतीतिः या भवति तादृश प्रतीतेः कारणेन सत्ता एका सिद्धा। आकाशे कथम एकत्वं तद्दृष्टान्तेन सिद्ध्यति इत्युक्ते शब्दलिङ्गा विशेषात् सर्वेषां शब्दानाम् एकाश्रयत्वेन सर्वत्र अनुभूतम्। तस्मात् अयं शब्दः अत्र आकाशे, अयं शब्दोऽप्याकाशे, अयं शब्दोऽप्याकाशे इति अनुगत शब्दाश्रयत्वेन नानाशब्दानाम् आश्रयत्वेन सिद्धद्रव्यम् एकमित्येवं रूपेण प्रतीतिरस्ति। तथैव प्रतीतिः अन्यथा कल्पनागौरवम्। अनेकाश्रय कल्पने कल्पनागौरवमित्यतः एकाश्रय कल्पने लाघवमित्यतः यथा अनुगत प्रतीति निर्वहणार्थं सत्ता एकत्वेन स्वीकृता तथैव शब्दानां नानाशब्दानाम् अनेकाश्रय कल्पने कल्पनागौरवमित्यतः एकाश्रयः सिद्धः। अन्यदपि शाकाशं कल्पनीयं तदपि शब्द एव लिंगम तच्च विशिष्टं न च विशेषाधिकं भेदकसाधकं लिंगान्तरम् अस्ति। अस्तु, किं तेन एकः शब्दः तस्य एकः आकाशः, अपरः शब्दः तस्य अपरः आकाशः, अपरः शब्दः तस्याप्यपरः आकाशः इति आकाशानां नानात्वं स्वीकृतं। किं तेन भवतां तु कोऽपि क्लेशो नास्ति। आकाशाः नाना तिष्ठन्ति, किं तेन इति चेत् लिंगं नास्ति तथा कल्पयितुं। यतः भेदकं किंचित् स्यात्, शब्द एव लिंगं तदाश्रयत्वेन एकं साध्यते चेत् शब्दस्य आश्रयः प्राप्तः। परन्तु शब्दं लिंगं कृत्वा तद् विशिष्टं किंचित् अन्यद् विशेषाधकं किमपि भेदसाधकं किंचित् लिंगान्तरं नास्ति। यथा आत्मनां भेदसाधनाय लिंगान्तरमस्ति, ज्ञानमस्ति, तद् ज्ञानं प्रत्यात्मनियतं भिन्नं ज्ञानं भवति। तथा प्रत्यात्मनियतं भिन्नं ज्ञानमेव लिंगं स्वीकृत्य अस्माभिः नानात्मानः स्वीकृताः। तथा आकाशनानात्वं स्वीकर्तुं प्रातिस्विकशब्दाः न दृष्टाः। शब्दस्तु प्रातिस्विकशब्दाः न दृष्टाः। यथा ज्ञानानि भिन्नानि भवन्ति विषयभेदेन, तथा प्रातिस्विकशब्दाः न दृष्टाः। सर्वे शब्दाः एकाश्रय निष्ठाश्चेदपि ते उत्पत्तुम् अर्हन्ति इत्यतः तत्र विशेषलिंगं किमपि नास्ति ज्ञानवत्। तस्मात् आकाशम् एकम्। तदनुविधानात् एकपृथक्त्वञ्च एकत्वानुविधानात् एकपृथक्त्वञ्च। एवञ्च यथा एकत्वं सिद्धं तथा एकपृथक्त्वमपि सिद्धम्। एकपृथक्त्वमिति कश्चित् गुणः, एकपृथक्त्वं द्विपृथक्त्वमिति कश्चित् गुणविशेषः वैशेषिकैः कल्पितः। किमर्थम् एकपृथक्त्वं द्विपृथक्त्वम् इत्युक्ते पृथक्त्वं नाम इदम् अस्मात् पृथक् इति प्रतीति सिद्धः गुणः। यथा इदं पृथक्, हस्तद्वयं पृथक्, हस्तद्वयं पृथक् कृत्य दर्शयितुं शक्यते। इदं पृथक्, अत्र पृथक्त्वमस्ति अनयोर्मध्ये। परन्तु नीरक्षीरयोः एकीकारे, नीरक्षीरयोः संयोगे सति पृथक्त्वं कल्पयितुं न शक्यते। यथा नीरं पृथक्, क्षीरं पृथक् इदानीं वक्तुं न शक्यते, यदा अपृथक् जातम्। एवञ्च नीरक्षीरयोः मध्ये पृथक्त्वं नास्ति। तथा गुणद्रव्ययोः मध्ये भेदो वर्तते परन्तु पृथक्त्वं नास्ति। नीरक्षीरयोर्मध्ये भेदो वर्तते परन्तु पृथक्त्वं नास्ति। तथा गुणद्रव्ययोर्मध्ये भेदो वर्तते, गुणः भिन्नः द्रव्यं भिन्नं परन्तु पृथक्त्वं नास्ति। यथा पटे पटगतगुणः श्वेतरूपं यद्वर्तते तयोर्मध्ये पृथक्त्वं नास्ति। एवञ्च भेदः भिन्नः पृथक्त्वं भिन्नं, भेदः अस्ति परन्तु पृथक्त्वं नास्ति। एवञ्च एतत् पृथक्त्वम् इत्युच्यते। एवञ्च पृथक्त्वं कस्मात्, द्रव्यस्य गुणापेक्षया भेदोऽपि अस्ति पृथक्त्वमपि अस्ति द्रव्यस्य। परन्तु द्रव्यस्य पृथक्त्वम् अस्ति, तत् पृथक्त्वं गुणे नास्ति, गुणे गुणाङ्गीकारात्। कदाचित् द्विपृथक्त्वमपेक्षितं। यथा पश्यन्तु, द्वाभ्यां वस्तुभ्यां यदि पृथक्त्वं भवति द्विपृथक्त्वम् आयाति। परन्तु द्विपृथक्त्वं किमर्थम् अपेक्षितम् इति चेत्, पश्यतां परमाणुद्वयमस्ति, परमाणुद्वयेन द्वणुकम् उत्पद्यते।
एवञ्च द्वणुकं तावत् अस्मादपि पृथक् नास्ति, अस्मादपि पृथक् नास्ति, अनयोर्मध्ये तावत् पृथक्त्वमस्ति। परमाणुद्वये तावत् भेदोऽप्यस्ति, पृथक्त्वमपि अस्ति, परन्तु द्वणुकस्य परमाणुद्वयेन सह पृथक्त्वं नास्ति। तत् पृथक्त्वं नास्ति चेत् अत एव तत् पृथक् न दृश्यते। पृथक्त्वं न, तद् द्विपृथक्त्वं नास्ति इति वक्तव्यम्। एतस्मात् पृथक्त्वं द्विपृथक्त्वं तत्र नास्ति, परन्तु एकैकस्मादपि तयोः परस्परं पृथक् एकपृथक्त्वम् अस्ति, परन्तु द्विपृथक्त्वं नास्ति द्वणुकस्य। अत एव द्विपृथक्त्वम् इति पृथक् स्वीकर्तव्यमिति वैशेषिकाणाम् आशयः। विषये किञ्चित् विचारः करणीयः इतोपि, परन्तु एवम् एकपृथक्त्वं पृथक् द्विपृथक्त्वं स्वीक्रियते। यत्र एकमेव द्रव्यं तत्र एकत्वकारणात् एकपृथक्त्वमेव अलम् इति आकाशे एकपृथक्त्वमेव स्वीकृतम्, अन्यत्र नास्ति इति, अन्यत् द्विपृथक्त्वादिकम् आकाशे नास्ति इति अत्र उक्तं। तद्विषये इतोपि चर्चनीयमस्ति, किञ्चित् चर्चां करिष्यामः। एतावता वैशेषिक भाष्ये द्वितीयाह्निकं समाप्तं। द्वितीयाध्याये आद्यमाह्निकं समाप्तं, प्रथमाह्निकं समाप्तं, इतः परं द्वितीयाह्निकम् आरभ्यते। एतावता समापयिष्यामः। अद्य केऽपि प्रश्नाः सन्ति चेत् वदन्तु। अत्र प्रश्नाः केऽपि न लक्ष्यन्ते। सर्वेभ्यः प्रणामः। धन्यवादाः।